तं तथा कृपयाभीष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। कुतस्त्वाकशमलमिदं विषमे समुपस्थितम् अनार्यजुष्टं स्वर्गम् अकीर्तिकरमर्जुन। क्लैब्यं मा अश्मगमः पार्थ नैतत्तुपपद्यते क्षुद्रं हृदयदौर्बल्यं त्यक्तोत्तिष्ठ परन्तपः। कथं भीष्म अहं शङ्खे द्रोणं च मधुसूदन ईशुभिः प्रतियोत्स्यामि पूजार्वरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो अभोक्तुं भैक्ष्यमपीह लोके। हत्वार्थकामास्तु गुरूनिहैव भुञ्जीय भोगारुन्धिर्प्रदिग्धान्। न च त्वदिदकतरन्नुगर्यो यद्या जयेम यदि वा नो जयेयुः। यानेव हत्वा न जिजीविषाम अस्ते अवस्थिताः प्रमुखे धृतराष्ट्राः। कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः। यच्छ्रेयसा निश्चित ब्रूहि यतन्मे शिष्य अस्तेऽहं साधिमा त्वां प्रपन्नम्। न हि प्रपश्यामि ममापनुद्वाद यच्छोकमुच्चोषणमिन्द्रियाणाम् अवाज्य भूमावसपत्नमृद्धं राज्यं शूराणामपि चाधिपत्यम्। एवमुक्त्वा ऋषिकेशः गुडाकेशः परन्तपः न योत्स्य इति गोविन्दमुक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदमवच। अशोच्यानन्वशोचस्त्वं प्रज्ञावादाश्च भाषसे गतासूनश्च नानुशोचन्ति पण्डिताः। न त्वेवाहं जातु नाशं न त्वमनेमे जनाधिपाः न चैव न भविष्यामि सर्वे वयमतः परम्। देहिनो अस्मिन्यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिधीरशस्त्र न मुह्यति। मात्रा स्पर्शस्तु कौन्तेयः शीतोष्णसुखदुःखदा आगामपैनो अनित्यस्ता स्थितच्छस्व भारत। यं हि न व्यथयन्यतेते पुरुषं पुरुषर्षभः समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते। नासतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टो अन्तस्त्व न योस्तत्त्वदर्शिभिः। अविनाशी तु तद्विधि येन सर्वमिदं ततं विनाशं व्ययस्यास्य न कश्चित् कर्तुमर्हति। अन्त्वन्त इमे देहा नित्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्मादुध्यस्व भारत। य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ विजानीतो नायं हन्तिम न हन्यते। न जायते म्रियते वा कदाचित् त्रायं भूत्वा भविता वा न भूयः। अजो नित्यं शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदाविनाशिनं नित्यं य एनमजं व्ययम् कथं स पुरुषः पार्थकं घातयति हन्तिकम्। वाशांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि
तथा शरीराणि विहाय जीर्णा नन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शास्त्राणि नैनं दहति पावक न चैनं क्लेदयन्तापो न शोषयति मारुतः अच्छेद्यो अयं दाह्यो अयं क्लेद्यो अशोष्य एव च नित्यः सर्वगत अस्थाणुर्चलो अयं सनातनः अव्यक्तो अयं चिन्तो अयं विकारो अयं युच्यते तस्मादेवं विदितैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वां महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुव जन्ममृतस्य च तस्मादिपरिहारे अर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तं ध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेन माश्चर्यवद तथैव चान्यः आश्चर्यवचनमन्य शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यं वध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मपि चावेक्ष्य न विकम्पितुमर्हसि धर्मयाधियुदाच्यो अन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारं पावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि ततः स्वधर्मकीर्तिं च हित्वा पापमवास्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययाम् संभावितस्य चाकीर्तिं मरणादिति रिच्यते भयाद्रणादुपरान्त मस्यन्ते त्वां महारथा येषां च त्वां बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादाश्च बहुवदिष्यन्ति तवाहिताः निन्दन्तस्त्वसामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्रापस्य स्वर्गं जित्वा वा भोक्ष्यसे महिम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापं वापश्यसि एषा ते अभिहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकेह कुन्दनन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो अव्यवसायिनम् यामिमां पुष्पितां वाचं प्रवदन्त विपश्चितः वेदवादरता पार्थं नान्यदस्तीतिवादिनः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदाम क्रियाविशेषबहुलाम भोगैश्चर्यगतिप्रति भोगैश्चर्यप्रसक्तानां तया प्रतिचेतसां व्यवसायात्मिका बुद्धि समाधौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावनर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानता कर्मणेवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्मा
ते शङ्को अस्त्वकर्मणि योगस्थ कुरु कर्मणि संगम त्यक्त्वा धनंजय सिद्धै सिद्धयो समो भूत्वा समत्वं योग उच्यते दूरेण ह्योरं कर्म बुद्धियोगा धनंजय बुद्धौ शरणं विंछ कृपणा फल हेतवः बुद्धियुक्तो जहातिह उभे सुकृत दुष्कृते तस्माद्योगाय योज्यस्व योग कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्ध विनिर्मुक्ता पदं गच्छन्त्यनामयम् ते मोहकलिलं बुद्ध्यव्यक्तीतरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च प्रतिज्ञाते यदा अस्थास्यति निश्चला समाधावाचला बुद्धिस्तदा योगमवापश्यसि यस्य का भाषा समाधिस्तस्य केशव स्थिर्धि किं प्रभाषेत किमासीत व्रजेत किम प्रजहाति यदा कामांश सर्वान् पार्थ मनोगतान् आत्मैवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विगमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्ततधीमुनिरुच्यते यः सर्वत्रानभिस्त्रेह अस्तत्वप्राप्य शुभाशुभम् नाभिन्दन्ति न ते द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिताः यदा संहर्ते चायं कूर्मो अङ्गानिव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिताः विषया विनिर्वर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्यं परं दृष्टा निर्वर्तते यततोऽपि कौन्तेय पुरुषस्य विपश्चित इन्द्रियाणि प्रमाथिनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यशेन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगस्ते सुपूजायते संगात् स जायते कामः कामात् क्रोधो विजायते क्रोधाद् भवति सम्मोह सम्मोहात् च विभ्रमः स्मृतिभ्रंशाद् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेष विमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यै विधेयात्मा प्रसादं धिगच्छति प्रसादे सर्वदं खाना हानिरस्योपजायते प्रसन्नचेतसो यशु बुद्धि पर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभावयत शान्तिर्शान्तस्य कुतः सुखम् इन्द्रियाणां हि चर्तां यन्मनो अनुविधीयते तदस्य हरति प्रज्ञां वायुनावमिवाम्भसि तस्मादस्य महाबाहो निर्गृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिताः या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृतिं भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणं चलप्रतिष्ठं समुद्रमाप प्रविशन्ति यद्यत् तदत् कामामयं प्रविश्यन्ति सर्वे स शान्तिमाप्नोति न कामकामी
विहाय कामान्य सर्वान् पुमास्यरति निष्प्रियः निर्ममो निरङ्कार स शान्तिं धिगच्छति। येषां रामे स्थितः पार्थं नयनां प्राप्य विमुह्यति स्थित्वा श्यामन्तकाले अपि ब्रह्मनिर्वाणमृच्छन्ति।